श्री परमात्मने नमः। पद्मश्री स्वर्गीय डॉक्टर कपिल देव द्विवेदी नाम जन्म दिवसे आयोजित राष्ट्रीय व्याख्यान गोष्ठ्यां संस्कृत संवर्धने डॉक्टर कपिल देव द्विवेदी नाम अवदानम् इति विषये अद्य विश्वभारत्या सुपुत्र श्री भारतेन्दु महाभागे आयोजितम् अस्मिन् समारोहे सामवेदी अहम् ओम प्रकाश विश्वश्रोतृवर्येभ्यो प्रणमामि। उपस्थित प्राध्यापक गुरु आचार्य विद्वज्जनानाम् अध्यक्ष महोदयानां च अभिनंदनं करोमि। सर्वेभ्यो नमः। या संस्कृत भाषा सर्वासां विद्यानां मूलाधारा, शास्त्राणि अखिलानि च देववाण्यामेव निबद्धाः लिखिताः सन्ति। नीतिशास्त्रेषु संस्कृत विद्याया सर्वोच्च महत्वं वर्णितम्। यथा हि विद्यानां नरस्य रूपमधिकं प्रच्छन्न गुप्तं धनं, विद्या भोगकरी यशः सुखकरी, विद्या गुरूणां गुरु, विद्या बन्धुजनो विदेशगमने, विद्या परा देवता, विद्या राजसु पूज्यते न तु धनम्, विद्या विहीना पशु। अन्यत्रापि कथितं विद्या ददाति विनयं, विद्यया अमृतमश्नुते, तथा सा विद्या या विमुक्तये। इत्यादि सूक्तीनाम् अभिप्रायः अस्माकं पद्मश्री डॉक्टर कपिल देव द्विवेदीनां जीवने प्रत्यक्षं चरितार्थम् आसीत्। आधुनिके युगे संस्कृत प्रचारकेषु विचारकेषु लेखकेषु डॉक्टर कपिल देव द्विवेदीनां स्थानम् अति उच्चतरं महत्वपूर्णं च विद्यते। संस्कृत व्याकरण शिक्षणार्थं विविधाः ग्रन्थाः निर्मिताः, यथा रचनानुवाद कौमुदी, संस्कृत निबंध शतकम्। अस्मिन् लघुग्रन्थे शास्त्रीय दार्शनिक काव्यशास्त्रीय साहित्यिक भाषा वैज्ञानिक सांस्कृतिक सामाजिक आर्थिक राष्ट्रीय शैक्षिकादि विषयाः निबद्धाः सन्ति। ग्रन्थाः स्नातकोत्तर छात्राणां कृते भाषा विज्ञानम् एवं भाषाशास्त्र विज्ञानं विषये महत्वपूर्णाः सन्ति।
अत्र अहं द्विवेदी महाभागानाम् एकं निबन्धं पठामि। विद्या विषये कस्यापि वस्तुनः यथार्थतः ज्ञानं विद्या इति कथ्यते। संसारे यानि धनानि सन्ति तेषु विद्या सर्वश्रेष्ठं धनमस्ति। विद्यया मनुष्यः स्वकीयं कर्तव्यम् अकर्तव्यं च जानाति। विद्यया एव मनुष्यः जानाति यत् संसारे कः धर्म कः अधर्म, किं पापं किं च पुण्यम् इति। विद्यया एव मनुष्यः सन्मार्गम् अनुसरति, कुमार्गं च परित्यजति। विद्यया एव मनुष्यः यथार्थतः मनुष्यः भवति। यः विद्याहीनः अस्ति स स्वकीयं कर्तव्यं न जानाति। अतः कथ्यते विद्याविहीनः पशुः। अर्थात् विद्यया रहितः नरः पशुः भवति। सर्वाणि धनानि व्यये कृते न्यूनानि भवन्ति, परन्तु विद्या व्यये कृते वर्धते। विद्यया मनुष्यस्य सम्मानं भवति। विद्वान् मनुष्यः सर्वत्र सम्मानं लभते। राजा स्वदेशे एव पूज्यते, परन्तु विद्वान् सम्पूर्णे जगति आदरं प्राप्नोति। सर्वेषाम् एतत् कर्तव्यमस्ति यत् ते परिश्रमेण विद्यां पठेयुः। अस्मिन् निबन्धे विद्यायाः महत्त्वं प्रतिपादितम्। डॉक्टर कपिल देव महोदयः विश्वप्रसिद्धः संस्कृतज्ञः वेदविद्वांसः आसन्। अस्मिन् जन्मदिवससमारोहे तेषाम् अवदानं योगदानं, ज्ञानदानं, विद्यादानं, ब्रह्मदानं स्मर्यते। काव्यरूपेण मया लिखितम् अवदानं योगदानं द्विवेदीनां योगदानं ज्ञानदानं ब्रह्मदानं कपिलदेवानां ज्ञानदानम्। जन्मदिवस समारोह पुण्यस्मृतौ हि समारोह। राष्ट्रीयगोष्ठी व्याख्यानम् कपिलऋषीणामनुदानम्। संस्कृतसंवर्धने आजीवनं कृत उद्योगः प्राणापणम्। विश्वभारत्या उत्थानं द्विवेदीनां सम्मानम्। वेदामृतस्य कर्तासीत् संस्कृतविद्या भर्तासीत्।
भारतेन्दूनाम् आह्वानं कुर्मो वयं तव गुणगानम् अवदानं योगदानं वयं स्मरामो वेददानम् प्रथतु दिग्दिगन्ते कीर्ति देश विदेशे संस्कृति कुर्मो वयम् आह्वानं भवतु मङ्गलं ब्रह्मदानम् यावत् गिरयः स्थास्यन्ति गङ्गादिनद्यः प्रस्रवन्ति यावत् संस्कृत परिमाणं देवस्य कपिलः अभिधानम् अवदानं योगदानं तावद्भविता अनुदानम् हे दीन दयालु ओम प्रभो करतु संस्कृतं बुद्धि प्रभो ज्ञानपुरीणां कल्याणं द्विवेदीनां भरज्ञानम् अवदानं योगदानं प्रथतु जगति ब्रह्मदानम् भवतु विस्तृतं वेदज्ञानम् एवं अस्मिन् जन्मदिवस समारोहे डॉक्टर कपिल देव द्विवेदी महोदयानां अस्माकं गुरवः आदर्श शिक्षकाः आसन्। संस्कृत छात्राणां कृते तेषां भावना उपदेशः संदेशः अतीव उदात्तः लिखितम्। गुरु विषये यत् किमपि लिखितम् अहम् उदाहरामि। डॉक्टर कपिल देव द्विवेदी महाभागा आदर्श गुरवः आसन्। आदर्श गुरुः कः भवति? अत्र प्रतिपादितं तेषां वचनानि अहं पठामि। शास्त्रेषु गुरो बहुमहत्त्वं वर्णितम् अस्ति। गुरु मनुष्यं करोति। आदर्शः गुरु सः अस्ति यः यथा छात्रान् उपदिशति तथैव स्वयमपि आचरणं करोति।
छात्रा गुरुं दृष्ट्वा तस्य आचरणं च दृष्ट्वा तथैव आचरणं कुर्वन्ति। आदर्शगुरो कर्तव्यमस्ति यत् स शिष्यं पुत्रवत् गणयेत्, तं पापात् निवारयेत्, तं सन्मार्गं मानयेत्, तं सद्गुणान् शिक्षयेत्, तं सत्कर्मषु योजयेत्, तं हितकार्येषु नियोजयेत्, तं सर्वाः विद्याः स्नेहेन पाठयेत्। आदर्शः गुरु सदा छात्राणां हितमिच्छति, शिष्याणां हितार्थं बहूनि दुःखानि अपि सहते, परन्तु सदैव तेषां हितं करोति। स सदा स्वसमयं पठने पाठने च यापयति। आदर्शः गुरु आस्तिकः धार्मिकः विनीतः सुशीलः सदाचारी च भवति, स सदैव वन्दनीयः भवति। एवं डॉक्टर कपिल देव द्विवेदी महाभागाः स्वजीवने यावज्जीवन आदर्शगुरवः आसन्। तस्मै श्री गुरवे नमः। प्रणमामि पुनः पुनः भूयो भूयः। छात्राणां कृते यत्किमपि आवश्यकं सदुपदेशं निबन्धसंग्रहे निबन्धशतके वर्णितम्। अहमपि अत्र छात्राणां कृते पाठयामि। अतीव उदात्तचरित्रं छात्राणां कर्तव्यम्। छात्राणां प्रधानं कर्तव्यमस्ति यत् ते स्वगुरूणाम् आज्ञां पालयन्तु। गुरूणाम् आज्ञायाः पालनं छात्राणां पवित्रं कर्तव्यमस्ति। गुरूणाम् आज्ञायाः पालनेन एव छात्रः संसारे उन्नतिं कर्तुं समर्थः भवति। गुरूणाम् आशीर्वादेन एव छात्रः सर्वाः विद्याः सरलतया शिक्ष्यते। छात्राणां कर्तव्यमस्ति यत् ते गुरूणां सेवां कुर्वन्तु। सावधानतया विद्यां पठन्तु। विद्याया अध्ययने चित्तं ददतु। सत्कर्मसु प्रवृत्ता भवन्तु। दुर्गुणेभ्यः निवृत्ता भवन्तु। आस्तिकाः भवन्तु। पापेभ्यः विरमन्तु। सदाचारस्य पालने मनः योजयन्तु। ब्रह्मचर्यं पालयन्तु। विनीता सुशीला च भवन्तु। मातॄणां पितॄणां च सेवां कुर्वन्तु। स्वज्येष्ठानाम् आज्ञां पालयन्तु। सदा स्वस्य उन्नत्यै च प्रयत्नं कुर्वन्तु। ये छात्रा शिष्या एवं प्रकारेण स्वकीयं जीवनं यापयन्ति, ते जीवने उन्नतिं कुर्वन्ति, सफला च भवन्ति। छात्राणां प्रति
एतत् उपदेशः आदेशः कर्तव्यः अतीव प्रभावोत्पादकः अस्ति। ते निबंध संग्रहे अस्माकं भारत देशस्य विषयेपि लिखन्ति। आर्यावर्तः भारतवर्षः अस्माकं देशः भारतवर्षं अतीव उत्तम विधिना अत्र वर्णितम्। अहं तेषां निबन्धः पठामि। भारतवर्षम् भारतवर्षम् अस्माकं जन्मभूमिः अस्ति। भारतः देशः संसारे प्रसिद्धः अस्ति। अस्य एव अन्नेन जलेन वायुना च वयं पालिताः पोषिताः च भवाम। इयं जन्मभूमिः भारतभूमिः अस्माकं माता अस्ति। अस्याः महिमा वर्णयितुं न शक्यते। इयं सा भारतभूमिः अस्ति यत्र बहवः महर्षयः देशभक्ताः महाराजाः च अभवन्। ये स्वबुद्धिबलेन स्वबाहुबलेन च विश्वस्य विजयम् अकुर्वन्। यदा सर्वस्मिन् जगति अविद्यायाः प्रसारः आसीत् तदा अत्र ऋषयः वेदानां गानं कुर्वन्ति स्म। ते विदेशान् गत्वा ज्ञानस्य प्रसारम् अकुर्वन्। अत्र एव श्रीरामचन्द्रः श्रीकृष्णः गौतमबुद्धः शङ्कराचार्यः ऋषिदयानन्दः विवेकानन्दः अन्ये च बहवः महापुरुषाः अभवन्। येषां नाम न केवलं भारतवर्षे अपितु समस्ते जगति प्रसिद्धमस्ति। अस्माकं कर्तव्यमस्ति यत् वयं भारतवर्षस्य सदा उन्नतिं कुर्याम, सदा अस्य रक्षां च कुर्याम। अस्माकं डॉक्टर कपिल देव द्विवेदी महाभागाः भारतवर्षस्य विद्याया संस्कृतभाषायापि अमृतपुत्राः सन्ति। संस्कृतविद्या प्रभायां रतः आर्यावर्तस्य आकाशे जाज्वल्यमान नक्षत्राः सन्ति। तेषाम् इयं रचना प्रेरणाप्रदा देशभक्तिपूर्णा आसीत्। तेषाम् इदं वर्णनम् अद्यतने राष्ट्रे श्रवणयोग्यम् अस्ति। सम्प्रति अस्माकं देशः भारतवर्षः शत्रुदेशैः असुरक्षितः कृतो वर्तते।
हिमगिरि मुकुट कश्मीर त्रिविष्टपादि सीमायां युद्धस्थिति विभीषिका दृश्यते। स्वदेश रक्षार्थमपि श्रीमन्ते डॉक्टर कपिलदेव द्विवेदी महाभागै उद्बोधनं कृतं। यः समसामयिकं वर्तते तेषां वचनानि अत्र उद्धृतं करोमि। स्वदेश रक्षा। जगति स्वकीयः देशः सर्वोत्तमः मन्यते। उच्यते च जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। स्वदेशः स्वर्गादपि गुरुतरः पूजनीयः च अस्ति। जगति ये देशा उन्नताः सन्ति ते सर्वे एव स्वदेशं सर्वोत्तमं मन्यन्ते। ते स्वदेशस्य कृते सर्वस्वम् अपि त्यक्तुम् उद्यताः भवन्ति। स्वदेशस्य रक्षा मनुष्यस्य सर्वोत्तमं कर्तव्यमस्ति। यदि देशः सुरक्षितः अस्ति तर्हि देशे उद्योगाः सर्वा योजनाः च सफलाः भविष्यन्ति च। यदि देशः असुरक्षितः तर्हि केनापि प्रकारेण देशस्य उन्नतिः न सम्भवति। अस्माकं ये महापुरुषा अभवन् ते सर्वे अपि देशस्य रक्षार्थं बहूनि दुःखानि असहन्त। यथा श्री महाराणा प्रतापः, श्री वीर शिवाजी, श्री सुभाष चंद्रः, श्री सावरकर महोदय, भगत सिंह आदि लक्ष्य संख्यकाः देशभक्ता देशरक्षायै बहूनि दुःखानि असहन्त। जीवनं च सफलं कृतवन्तः। स्वदेशस्य रक्षा सर्वेषामेव प्रधानं कर्तव्यमस्ति। अस्मिन् जन्मदिवसे मदीया श्रद्धांजलि पुण्यस्मृतिः काव्यरूपेण प्रकटयामि। यत्किमपि मया संक्षिप्तरूपेण लिखितम् अत्र सर्वेषां समक्षे पठामि। जयतु देव हे कपिलाख्यः आचार्य द्विवेदी सुरजात्यः। विश्वभारती अनुसंधाने परिषदि ज्ञानपुरस्याद्यः। जयतु देव हे कपिलाख्य। या गीर्वाणगी देववाणी वाग्देवी या अमृतपाणी। लोके तस्या प्रचारक त्वं चेतासि जनप्राणी। जन्म जयन्त्यां विद्वांसः सर्वेत्र स्मरणं कुर्वन्तः।
तव गुण देवा गायन्त धन्य धन्येति भाषन्त। सरल सुबोधित भाषायां संस्कृत शिक्षण